नमस्ते प्रिय प्रेक्षकाः समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। अन्तर्देशीय दारिद्र्य सूचिकायाम् അതിന്യൂനദാരിദ്ര്യ വിഭാगे प्रथमस्थानं कुवैत् राष्ट्रं पुनरपि अलं चकार। सौदी अरेबिया राष्ट्रे दमां 9 स्थानात् मादक औषधानि गृहीतवन्तः। वार्ताः सविस्तरम्। सौदी अरेबिया राष्ट्रे दमां 9 स्थानात् अत्यन्तं मादक औषधानि अधिकारिणः गृहीतवन्तः। भक्ष्यवस्तुभिः साकम् अत्यन्तगोप्यरूपेण एव ते दृष्टाः। एकं सौदीवासिनम् अपरं जोर्दानी पौरं च रक्षिपुरुषैः निगृहीतौ। मादकवस्तूनाम् उपभोगं विक्रयं व्यापारं च अत्यन्तगौरवम् आगस्करमिति सौदी अधिकारिणः मन्यन्ते। कोच्चि इंग्लैंड विमानसेवा स्थगयितुम् एयर इंडिया संघः निश्चिताय इति वार्ता अहं पूर्वं सूचितवान् खलु। अस्मिन् विषये अधुना नूतन पुरोगतिः आगच्छति। कोच्चि विमानपत्तन मुख्य प्रबन्धकः श्री सुहाल IAS एतस्मिन् विषये एयर इंडिया अधिकृतान् स्थगितम् उपेक्ष्य विमानयात्रा लाभकरं कर्तुं स्थगितविमर्शम् अकरोत्। अधुना प्रतिवारं 3 दिनानि सेवां कुर्वन्ति। प्रतिदिनेषु यात्राम् आरभ्य लाभकरं कर्तुं निर्देशाः चर्चायाम् आगताः इति कथ्यते। धन्यवादः।